शतानी च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा। अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा। मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन् परं पदमवाप्नोति तन्नेरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा। बृहस्पतिस्तुता देवी वागीशेन महात्मना। आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयश्चन्ना। देव्युवाच। हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम्। स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा।